अस्य श्रीसूर्यसहस्रनामस्तोत्रस्य वेदव्यासऋषेः अनुष्टुप् छन्दः सविता देवता सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानम् ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायण सरसिजासनः सन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुधृतशङ्खचक्रः। स्तोत्रम् ॐ विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः। कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धे महात्मा सुमहाबलः। प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः। भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः। शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः। वरेण्यो वरदो योगी सुसंयुक्तप्रकाशकः। प्राप्तयानः परप्राणः भूतात्मा प्रियतप्रियः। नयः सहस्रपात् साधु दिव्यकुण्डलमण्डितः। अव्यङ्गधारी धीरात्मा सविता वायुवाहनः। समाहितमतिर्दाता विधाता कृतमङ्गलः। कपर्दी कल्पपाद्रुद्रः सुमना धर्मवत्सलः। समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः। अविचिन्त्यवपुश्रेष्ठो महायोगी महेश्वरः। कान्तः कामारिराराध्यो नियतात्मा निराकुलः। कामः कारुणिकः कर्ता कमलाकरबोधनः। सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः। संजीवनो जीवनाथो जयो जीवो जगत्पतिः। अयुक्तो विश्वनिलयः संविभागी वृषध्वजः। वृषाकपिः कल्पकर्ता कल्पान्तकरणो रविः। एकचक्ररथो मौनी सुरथो रथिनां वरः। सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः। दिव्यकृत्तिनकृद्देवो देवदेवो दिवस्पतिः। दीननाथो हरो होता दिव्यबाहुर्दिवाकरः। यज्ञो यज्ञपतिः पूषा स्वर्णरेता परावरः। परापरज्ञस्तरणिरंशुमाली मनोहरः। प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान्। सदा गतिर्गन्धवहो विहितो विधिराशुगः। पतङ्गः पतगः स्थाणुर्विहङ्गो विहगोवरः। हरियस्वो हर्वितास्वश्च हरिदस्वो जगत्प्रियः। त्र्यम्बकः सर्वदमनो भावितात्माभिषग्वरः। आलोककृल्लोकनाथो लोकालोकनमस्कृतः। कालः कल्पान्तको वह्निस्तपनः सम्प्रतापनः। विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः। सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः। खगप्रतद्दनो धन्यो हयगो वाग्विशारदः। श्रीमानसशिरो वाग्मी श्रीपतिः श्रीनिकेतनः। श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः। कामचारी महोमायो महोग्रो विदितामयः। तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः। कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथी। हिरण्यरेता सप्ताश्वप्रयतात्मा परन्तपः। बुद्धिमानमरश्रेष्ठो रोचिष्णुः पाकशासनः। समुद्रो धनदो धाता मान्धाता कस्पलापहः। तमोज्ञोध्वान्तः वह्निर्होतान्तःकरणो गुहः। पशुमान् प्रयतानन्दो भूतेशः श्रीमताम्बरः। नित्योदितो नित्यरथः सुरेशः सुरपूजितः। अजितो विजितो जेता जङ्गमस्थावरात्मकः। जीवानन्दो नित्यगामी विजेता विजयप्रदः। पज्जन्योग्यस्थितिस्थेयस्थविरोधनिरञ्जनः। प्रद्योतनो रथा
आसन्दगामी तिग्मांसुद्धर्मांसुद्दीप्तदीधितिः सहस्रदीधितित्रत्न सहस्रांसुद्दिवाकरः गभस्तिमान् दीधितिमान् स्रक्तिमणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसाम्पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानोचितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिश्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहत्ता संयमो यमः प्रणतातिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतस्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकरायुष्मान् अरोषः सुखदः सुखे व्याधिः सुखदः सौख्यं कल्याणः कलताम्बरः आरोग्यकारणं सिद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् रत्नो बुधो महान् प्राणवान् धृतिमान् धर्मो घर्मकर्तारुचप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांसुर्विद्योतनोद्योतः सहस्रकिरणकृति केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यकरः कविः कल्याणकृत् कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवच्चावच्चसोज्ज्वलः वच्चस्वी वच्चसामीशस्त्रैलोक्येशो वशानुगः तेजस्वी सुयशावश्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगस्येखगतिराशुगो गतिमान् खगः गोपते गृहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्मानसुरान्तकः रक्षोज्ञो विज्ञशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्यविशेषकः शिष्टाचारः शुभाचारः स्वचाराचार तत्परः मन्दारो माठरो वेणुक्षुधा पक्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर्वरीयां सुरवरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावत्तो युगाधिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धिदो नलः बलभृद्बलदो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्रः पद्मयो
पद्मेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासः कृष्णवासा दिग्वासास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपस्कन्दः परपुरञ्जयः शक्तिमाञ्जलधृग्भास्वान्मोक्षहेतुरयोनिजः सर्वदस्यजितादस्सो दुःस्वप्नाशुभनाशनः माङ्गल्यकर्ता तरणिर्वेगवान् कस्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्ति द्युतिरेशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्योषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः प्रभाकरो जितरिपुः सुजनोरुणसारथिः गुणासीसुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपते ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितशीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्रथितः प्रयतात्मा स्थिरात्मकः शतबिन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतितस्थितः अनिद्यस्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निद्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधिः शान्तिः क्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराहः प्रियकृतात्मा भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्ररथ एकाकी सप्तसप्तिः परात्परः सर्वोदधिस्थितकरः स्थितिस्थेयस्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवास्तत्त्वमोङ्कारस्त्रिषु संस्थितः सङ्कल्पयोनिर्दिनकृत् भगवान् कारणापहः नीलकण्ठो धनाध्यक्षश्चतुर्वेदप्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रहे विमलो बिन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद्विद्यावान् विदितो बली घर्मदो हिमदो हासः कृष्णवर्मात्सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्ताच्चिः सप्ततुरगः सप्तलोकनमस्कृतः सम्पूर्णोऽथ जगन्नाथ सुमनास्नप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अङ्गिरः पतिकालज्ञो धूमकेतुः सुकेतनः सुखे सुखप्रदः सौख्यः कान्तिः कान्तिप्रियो मुनिः सन्तापनः सन्तपनः आतपस्तपसाम्पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्थः खञ्जनो जगतां पतिः जगत्पिता प्रीतमनः सर्वखर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेतासुरारिः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः
पुष्करस्तापि अवात् कपिरपाम्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनक्षेमः शूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वतगुरुर्मृत्यो धर्मनित्यो महाव्रतः प्रलम्बहारसञ्चारी प्रद्योतो द्योतितानलः सन्तापहृत्परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारगतिविच्छेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्राक्षी रत्नगर्भो पराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकदृङ्महोत्साहो महामायो महाशनः वीरशक्तिमतां श्रेष्ठः सर्वशस्त्रभृताम्बरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विबद्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस्त्रक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता समितिञ्जयः शाङ्गधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठी जनाकपाली दिवि स्थितः वदान्यो वासुकिर्वैद्य आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदित्य वेशो मुकुटी पद्महस्तो हिमांशुभृत् सितप्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुर्निर्देश्यो महालयः महारथो महानीशः शेषः सत्वरजस्तमः धृतातपत्रप्रतिमो विमर्शी निर्णयस्थितः अहिंसकः शुद्धमतिरद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहरवपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियश्चत्करो ग्रहे स्वस्तिमिरापहः स्तैहिकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपोदितिजो रत्नकान्तिप्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथः स्वर्णरथः निरालम्बो गगनगो धर्मकर्मप्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमांस्तथा च धनधान्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीयगुणोन्नृणी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरः सिद्धः सन्ध्यावन्दनवन्दितः साम्राज्यधाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवानप्रमेयपराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि नाम्नां सहस्रं सवितुः पराशर्यो यदाहमे धन्यं यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानुर्नामानुकीर्तनात् यस्त्विदं शृणुयान्नित्यं पठेत्वा प्रयतो नरः अक्षयं सुखमन्नाद्यं भवेत् तस्योपसाधितं नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्यमाश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् स सुखी प्रियदर्शनः जीवेत् वर्षशतायुश्च सर्व
सर्वव्याधिविवर्जितः नाम्नां सहस्रमिदमं सुमतः पठेत्यः प्रातः शुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूताः सुपर्णमिव सर्वमहोरगेन्द्राः। इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रं सम्पूर्णम्। शतनामावलिः। ॐ सूर्याय नमः, ॐ अर्यण्ये नमः, ॐ भगाय नमः, ॐ त्वष्ट्रे नमः, ॐ पूष्णे नमः, ॐ अर्काय नमः, ॐ सवित्रे नमः, ॐ रवये नमः, ॐ गभस्तिमते नमः, ॐ अजाय नमः, ॐ कालाय नमः, ॐ मृत्यवे नमः, ॐ धात्रे नमः, ॐ प्रभाकराय नमः, ॐ पृथिव्यै नमः, ॐ अपाय नमः, ॐ तेजसे नमः, ॐ खाय नमः, ॐ वायवे नमः, ॐ परायणाय नमः, ॐ सोमाय नमः, ॐ बृहस्पतये नमः, ॐ शुक्राय नमः, ॐ बुधाय नमः, ॐ अङ्गारकाय नमः, ॐ इन्द्राय नमः, ॐ विवस्वते नमः, ॐ दीप्तांशवे नमः, ॐ शुचये नमः, ॐ सौरये नमः, ॐ शनैश्चराय नमः, ॐ ब्रह्मणे नमः, ॐ विष्णवे नमः, ॐ रुद्राय नमः, ॐ स्कन्दाय नमः, ॐ वैश्रवणाय नमः, ॐ यमाय नमः, ॐ वैद्युताय नमः, ॐ जाठराय नमः, ॐ अग्नये नमः, ॐ ऐन्धनाय नमः, ॐ तेजसाम्पतये नमः, ॐ धर्मध्वजाय नमः, ॐ वेदकर्त्रे नमः, ॐ वेदाङ्गाय नमः, ॐ वेदवाहनाय नमः, ॐ कृताय नमः, ॐ त्रेत्रे नमः, ॐ द्वापराय नमः, ॐ कलये नमः, ॐ सर्वामराश्रयाय नमः, ॐ कलाकाष्ठाय नमः, ॐ मुहूर्ताय नमः, ॐ पक्षाय नमः, ॐ मासाय नमः, ॐ ऋतवे नमः, ॐ संवत्सरकराय नमः, ॐ अश्वत्थाय नमः, ॐ कालचक्राय नमः, ॐ विभावसवे नमः, ॐ पुरुषाय नमः, ॐ शाश्वताय नमः, ॐ योगिने नमः, ॐ व्यक्ताव्यक्ताय नमः, ॐ सनातनाय नमः, ॐ लोकाध्यक्षाय नमः, ॐ प्रजाध्यक्षाय नमः, ॐ विश्वकर्मणे नमः, ॐ तमोनुदाय नमः, ॐ वरुणाय नमः, ॐ सागराय नमः, ॐ अंशवे नमः, ॐ जीमूताय नमः, ॐ जीवनाय नमः, ॐ अरिग्ने नमः, ॐ भूताश्रयाय नमः, ॐ भूतपतये नमः, ॐ सर्वभूतनिषेविताय नमः, ॐ मणये नमः, ॐ सुवर्णाय नमः, ॐ भूता
वरदाय नमः। ॐ शीघ्रगाय नमः। ॐ प्राणधारणाय नमः। ॐ धन्वन्तरये नमः। ॐ धूमकेतवे नमः। ॐ आदिदेवाय नमः। ॐ अदितेः सुताय नमः। ॐ द्वादशात्माय नमः। ॐ अरविन्दाक्षाय नमः। ॐ पित्रे नमः। ॐ मात्रे नमः। ॐ पितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्टपाय नमः। ॐ देहकर्त्रे नमः। ॐ प्रशान्तात्मने नमः। ॐ विश्वात्मने नमः। ॐ विश्वतोमुखाय नमः। ॐ चराचरात्मने नमः। ॐ सूक्ष्मात्मने नमः। ॐ मैत्रेण वपुषान्विताय नमः। इति श्रीमन्महाभारते आरण्यकपर्वणि तृतीयोऽध्याये श्रीसूर्याष्टोत्तरशतनामा